सुन्दरकाण्डं चतुष्षष्टितमः सर्गः 23 श्लोकम्। उद्बदन्तं ननुद्वेदुको सर्वे ते हरियूतबाः कृत्वा काशं निराकाशं यत्रोक्षिप्ता युवाचलाः देम्बरं सकसोद्बद्य वेगवन्तप्लवङ्गमाः विनदन्तो महानादं गना वाधेरिता यदा अङ्गते हि अननु प्राप्ते सुग्रीवो वानरादिभग उवाच शौगोभगतं रामं कमललोचनं क्षमास्वसि भद्रं ते दृष्टा देवी न संशयः नागन्धोमिगसख्यादैः अददे समये हिनः न मत्सकाशम् आगच्छते कृत्ये हि विनिबाधिते युवराजो महाबाहुको प्लवतां प्रवरो अङ्गतः यद्यभ्यकृतकृत्यानाम् ईदृशः बक्रमक भवेत् दीनवदनो भ्रान्तविप्लुतमानसः पितृभैतामहं चैतत् पूर्वकैरभिरक्षितं न मे मधुवनं हन्यात् अकृष्टप्लवकेश्वरः कौशल्या सुप्रजा राम समास्वसि सुव्रत दृष्टा देवी न सन्देहो न चान्येन हनूमता न हि अन्यकर्मणो हेतुको साधनेस्य हनूमतः हनूमतिः सिद्धश्च मदिश्च मदिसत्तम व्यवयाशच्च वीर्यं च सूर्ये तेज इव ध्रुवं जाम्बवान् यत्र नेदा स्यात् अङ्गदश्च बलवेश्वरः हनुमां चाप्यधिष्ठाधा न तस्य कतिरण्यता मा पूचिन्ता समायुक्तः सम्प्रत्यभिदविक्रमः तद किल किल शब्दं शिश्रावासन्नम् अम्बरे हनुमत्कर्मदृप्तानां नर्तदां गाननौकशां किष्किन्धाम् उपयाधानां सिद्धिं कथयदामिव तदश्रुत्वा निनादं तं कवीनां कविषत्तमः आयधाञ्चितलाङ्गूलः शो अभवद्दृष्टमानसाः आजग्मुष्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनूमन्तं च वानरं ते अङ्गदप्रमुखा वीराः प्रकृष्टा च मुदान्विताः निवेदिर्हरिराजस्य समीपे राघवस्य च हनुमां च महाबाहुको प्रणम्य सरसा ततः नियदामक्षतां देवीं राघवाय निवेदयत् दृष्टा देवीति हनुमद्वदनाथ मृदोभवम् आकर्ण्यवचनं रामो हर्षमाभस लक्ष्मणः निश्चितार्थ ततस्तस्मिन् सुग्रीव भवनात्मजे लक्ष्मण प्रीतिमान् प्रीतं बहुमानादवेक्षत प्रीत्या च रममानोत राघवः परवीरः बहुमानेन मगता हनुमन्तम् अवेक्षत। इत्यासे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे चतुष्षष्टितमः सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय।